शर्धो मारुतं प्रवृक्ष ईशिषे त्वं वातैररुणैर्यासि शङ्घयस्त्वं पूषा विधतः पासि रुक्मना आभो राजानमध्वरस्य रुद्रगुं होतारगुं सत्यजगुं रोदस्यो अग्निं पुरातनहित्नो रचित्ताद्धिरण्यरूपमवसे कृणुध्वम् अग्निर्होतानिशसादाय जीजानुपस्थे मातुः सुरभावुलोके युवा कविः पुरुनिष्ठः हृता वा धत्ता कृष्टीनामुद मध्य इद्धः साध्वीमकर्देववीतिन्नो अद्य यज्ञस्य जिह्वामविदामगुह्या स आयुरागाच्छरभिर्वसा नो भद्रामकर्देवहूतिन्नो अद्य अक्रन्दधग्निस्तनयन्निपद्यौः क्षामारेरिहद्वीरुधः समञ्जन् सद्यो जज्ञानो विहिमिद्धो अक्षदारोदसी भानुना भात्यन्तः त्वेव सूनि पुर्वणि कहो तर्दोषावस्तोरेरिरे यज्ञियासः क्षामेव विश्वा भुवनानि यस्मिन् सगुंसौ भगानि दधिरे पावके तुभ्यन्ता अङ्गिरस्तमविश्वाः सुक्षितयः पृथग् अग्ने कामायमिरे अश्यामदं काममग्ने तवोद्यश्यामरयिगुं रयिवः सुवीरम् अश्यामवाजमभिवाजयन्तोऽश्यामद्युम्नमच राजरन्ते श्रेष्ठय्यविष्टभारताग्नेद्युमन्तमाभर वसो पुरुःस्पृहगुं रयिं सश्मितानस्तं यतोरोचनस्थाचरेभिर्नानदद्भिर्यविष्ठः यः पावकः पुरुतमः पुरूणि पृथून्यग्निरनुयाति भर्वन् आयुष्टे विश्वतो दधदयमग्निर्वरेण्यः उणस्ते प्राण आयति परायक्ष्मगुं सुवामिते आयुर्दा अग्ने हविषो जुषाणो घृतप्रतीको घृतयो निरेधि घृतं पीत्वा मधुजारुगव्यं पितेव पुत्रमभिरक्षतादिमम् तस्मै ते प्रतिहर्यते जातवेदो विचर्षणे अग्ने जनामि सुष्टुतिम् दिवः परिप्रथमम् जज्ञे अग्निरस्मद्वितीयम् परिजातवेदाः तृतीयमप्सु नृमणा अजस्रमिन्था न एनम् जलते स्वाधीः शुचिः पावकवन्द्योऽग्ने बृहद्विरोचसे त्वम् घृतेभिराहुतः दृशाणो रुक्म उर्व्याव्यद्यौर्दुर्मर्शमाय श्रिजे रुचानः अग्निरमृतो अभवद्वयोभिर्यते नन्द्योरजनयत्सुरेताः आयदिशे नृपतिम् तेज नच्छुचिरेतो निषिक्तम् द्यौरभीके अग्निःशर्धमनभज्यम् युवानग्स्वाधियम् जनयत्सूदयच्च स तेजीयसामनसात्वोत उत शिक्षस्वपत्यस्य शिक्षोः अग्ने रायो नृतमस्य प्रभूतौ भूयामते सुष्ठुतयश्च वस्वः अग्ने सहन्तमाभरद्युम्नस्य प्रासहारयिम् विश्वायश्चर्षणीरभ्यासावाजेषु सासहत् त्वमग्ने पृतनासहगुं रजिगुं सहस्वाभर त्वगुं हि सत्यो अद्भुतो दाता वाजस्य गोमतः उक्षान्नाय वशान्नाय सोमपृष्ठाय वेधसे स्तोमैर्निधे माग्नये बद्माहि सोनो अस्यद्मसद्मा चक्रे अग्निर्जनुषाज्मान्नम् सत्वन्न ऊर्ध्वसन ऊर्जन् धाराजेवजेन भृगे क्षेष्यन्तः अग्न आयोगुं शिपवस आसुवोर्जमिषञ्चनः आरे बाधस्व दुच्छुना
अग्नेपवस्वस्वपा अस्मे वर्चः सुवीर्यम् दधत्पोषकम् रयिम् मयि अग्नेपावकरोचिषा मन्द्रजा देवजिह्वजा आ देवान् वक्षियक्षि च स नः पावकलि दिवोऽग्ने देवागुम् इहावः उपयज्ञगुम् हविश्चनः अग्निःशुचिव्रततमश्शुचिर्विप्रशुचिः कविः शुचिरोचत आहुतः उदग्ने शुचयस्तव शुक्राभ्रादन्त ईरते तव ज्योतिगश्चर्चयः त्वमग्ने रुद्रो असुरो महो दिवः त्वगुं शब्धो मारुतम् वृक्ष ईशिषे त्वम् वातैररुणैर्यासि शङ्घजः त्वम् पूषा विधरः पासि नुत्मना हरिः ॐ భగవతా గీతం అంటే పరమాత్మచే చెప్పబడింది అని అర్థం. రామాయణం, భారతం, భాగవతం, ఇతిహాసం, పురాణాలు, ఉపపురాణాలు, ఉపోపపురాణాలు, కావ్యాలు, నాటకాలు, అలంకారాలు, శాస్త్రాలు, షడంగాలు, అలాగనే షడ్దర్శనాలు, స్మృతులు, ఆగమాలు, ఉపవేదాలు, వేదాలు, మొత్తం ఈ టాపిక్ నంతా కూడా కలబోసి ఒక్క గ్రంథంగా నేను చూడాలనుకుంటే, మొత్తం ఈ టాపిక్ నంతా ఒకటే పుస్తకంలా బైండ్ చేయాలనుకుంటే, ఒక్క రూపం ఇవ్వదలుచుకుంటే, ఆ ఏకైక రూపమే, సమగ్ర రూపమే, సమ్యగ్ రూపమే భగవద్గీత. పూజ్య శ్రీ పరిపూర్ణానంద స్వామి వారి ప్రవచనం శ్రీమద్ భగవద్గీత ప్రతిరోజు ఉదయం 7 గంటలకు.